अन्यानि उपनिषद्वाक्यानि इदानीं विचार्यन्ते। तत्र तावत् तत्त्वमसि इत्येतद् विचारितं, सर्वं खलु इदं ब्रह्म इत्येतद् विचारितम्। इदानीम् अहं ब्रह्मास्मि इति वाक्यं स्फुटं ब्रह्मणा आत्मनः अभेदं बोधयति इति तैरुच्यते। तत्र इदानीम् अहं ब्रह्मास्मि इति प्रकरणम् अवलोक्यते चेत् तत्र जीवस्य अवकाश एव नास्ति। यतः अहं ब्रह्मास्मि इत्येतस्मात् पूर्वं तदात्मानमेव अवेत् अहं ब्रह्मास्मि इति वर्तते। अवेत् ब्रह्म वा इदमग्र आसीत् तदात्मानमेव अवेत्, अवैत् इत्यर्थः। तदात्मानमेव अवैत् अहं ब्रह्मास्मि इति। तस्मात् तत्र अहं ब्रह्मास्मि इति ब्रह्मण एव अवगमः। ब्रह्म वा इदमग्रे आसीत् तदात्मानमेव अवेत् अहं ब्रह्मास्मि इति। एवं ब्रह्म आत्मानम् अहं ब्रह्मास्मि इति अवैत् इत्युक्ते जीवः ब्रह्मेति कथम् अवगम्यते? प्रकरणभावात् जीवस्य शङ्का न कार्या। तस्य जीवस्य अवकाशः एव नास्ति। केवलं ब्रह्मप्रकरणत्वात् ब्रह्म आत्मानं ब्रह्मत्वेन व्यजानात् इत्येव तत्र उच्यते। तस्मात् तत्र अभेदाशङ्का न कार्या इति परमात्मप्रकरणत्वात् तस्य जीवपरत्वप्रतिपादनं व्यर्थम् इति तन्निराक्रियते। एवं योऽहमस्मि ब्रह्माहमस्मि इति अन्यस्याम् उपनिषदि नारायणोपनिषदि श्रूयते। योऽहमस्मि ब्रह्माहमस्मि इति। यो ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं मां जुहोमि स्वाहा इति मन्त्रः। एतावान् मन्त्रभागः। तत्र यो अहमस्मि ब्रह्माहमस्मि इति स्फुटं जीवेन, इदं तु जीवप्रकरणं न परमात्मप्रकरणं। यः अहमस्मि ब्रह्माहमस्मि इति स्फुटं जीवेन ब्रह्मणः अभेदः प्रतिपाद्यते इति शङ्का सञ्जायते वस्तुतः। परन्तु तत्रापि ब्रह्मप्रतिपादनं ब्रह्मणा अभेदप्रतिपादनं न सङ्गच्छते। आद्यन्तम् अवलोकने इदं स्फुटीभवति। यतः तत्र एवमुच्यते, यो इदमपि परमात्मपरतयैव योजनीयं भवति। अहम् इति पदम् इदानीम् ऐतरेय उपनिषदि एकः मन्त्रः वर्तते। अह इति ब्रह्म तत्र आगतम् अहमिति इति। तत्रैवं श्रुतौ उच्यते अह इति ब्रह्म, अकारः ब्रह्मवाचकः। तत्र आगतं नामधेयं ब्रह्मणि, अकारवाच्ये ब्रह्मणि आगतम् अपरं नामधेयम् अहमिति। तस्मात् अहम् इत्येतत् पदम् अस्मच्छब्दरूपम् इत्येकः पक्षः। श्रुतौ अहम् इति अहेयत्वात् ब्रह्मापि उच्यते इति श्रुत्यैव निरूपितम्। एवं श्रुतिप्रक्रियाम् अजानता भवता केवलम् अस्मच्छब्दरूपं जानता अहम् इत्यस्य अस्मच्छब्दरूपत्वं भ्रान्तया अवगम्य एवमर्थः क्रियते। परन्तु श्रुतौ उच्यते अह इति ब्रह्म तत्र आगतम् अहमिति। अहम् इत्येतद् ब्रह्मणो नामधेयं, रहस्यं नामधेयम् इति। अभिधायां सम्भवितायां लक्षणश्रयः नैव लक्षणा न लक्षणा। अहमित्यत्र अहेयत्वाद् अहं नाम इति निरुक्तिः इयं। निरुक्तः यौगिको अर्थः न लाक्षणिको अर्थः। इदानीं लोके तस्मिन्नर्थे व्यवहारो नास्ति इत्येतावदेव। अत एव रूढिः द्विविधा उच्यते मध्वाचार्यैः, विद्वद्रूढिः लोकरूढिः इति। विद्वद्रूढिर्नाम वेदेषु यो अर्थः प्रसिद्धः सः विद्वद्रूढिः इत्युच्यते। वैदिकसम्प्रदायागतः अर्थः विद्वद्रूढिः इति। लोके तादृशी रूढिः मा भूत्, परन्तु वेदेषु तादृशी रूढिः वर्तते न लक्षणा। श्रुतिरेव वक्ति अहम् इति ब्रह्मणो नाम इति। अत्र स्वारस्यमेकं वर्तते। झण्डव्यवस्था वर्तते किल, तस्मिन् ग्रन्थे एतादृशम् एकं वाक्यं पठितम्। ऐ एम् इस् द सीक्रेट् नेम् आफ् गाड्। अहमस्मि इति ब्रह्मणः नामधेयमिति मध्वाचार्याः वदन्ति। झण्डव्यवस्था ग्रन्थे एतत् स्वरूपम् एकं वाक्यं वर्तते, ऐ एम् इस् द सीक्रेट् नेम् आफ् गाड् इति। आङ्ग्लभाषायां तस्य अनुवादः कृतः, तत् अन्यत्र पठितं मया। तर्हि एतत् समानार्थकं पदं तत्र दृश्यते। अहम् अस्मि इत्येतत् ब्रह्मणः नामधेयम् इति, रहस्यं नामधेयम् उपासनार्थम् इति। इयं प्रक्रिया भवद्भिः आश्रयितुं भवति। इष्टसाधनार्थं यत्किमपि अर्थं
यौगिकं नैव नैव एव श्रुतेः प्रक्रिया किल एतादृशी अस्माभिः अर्थसाधनार्थं स्वार्थसाधनार्थम् अयम् अर्थः नापेक्ष्यते किन्तु श्रुतौ अयमर्थः उक्त इति आश्रियते अत एव उक्तं मया अहम् इत्यस्य ब्रह्मनामधेयत्वं श्रुतावेव उक्तं नास्माभिः उक्तम् अहमिति तत्र आगतम् इति ब्रह्मणो नामधेयम् इति यं कमपि अर्थं साहसं बोधयन्ति भवन्तः नैव नैतत् साहसं यतः श्रुतिसम्प्रदायागतं तत्र इदानीं ये अर्थाः प्रचलिताः ये च शब्दाः प्रचलिताः ते अन्ये एव वेदप्रसिद्धाः शब्दाः तेषाम् अर्थाश्च अन्यादृशा एव अस्य अत्र अन्वयप्रमाणं किं कुत्र अहम् अत्र अहं ब्रह्मास्मि अथवा योऽहमस्मि ब्रह्मास्मि इत्यत्र अन्वयप्रमाणं किं नैव एवम् अर्थद्वयं सम्भवेत् अर्थद्वयं सम्भवेत् अहमस्मि इत्यत्र अभेदोऽप्यर्थः स्यात् एवम् अहम् इत्यस्य ब्रह्मपरतयापि अन्वयः स्यात् तत्र द्विविधं कारणं वर्तते एवमर्थकरणे एकं तावत् मया पूर्वमुक्तं श्रुतेः ऐकार्थ्यं सर्वासां श्रुतीनाम् एकपरतया अर्थकरणम् अपेक्षितम् इति सम्प्रदायः तस्मात् एकस्मिन् वेदवाक्ये एकः भेदपरतया अर्थः अपरस्मिन् श्रुतिवाक्ये अभेदपरतया अर्थः इति न सम्भवति तस्मात् सर्वासां श्रुतीनाम् एकस्मिन्नर्थे तात्पर्यम् अवसाययितुं सर्वाणि वाक्यानि भेदप्रतिपादकानि भगवत् पारम्यप्रतिपादकानि च अवश्यम् अभ्युपेयानि अद्वैतिभिः अयं न्यायः अङ्गीक्रियते वा अद्वैतिभिः अयं न्यायः अङ्गीक्रियते परन्तु तत्र सापेक्षः अयं न्यायः वेदशेषं सत्यं ते तु केवलम् उपनिषदः वेदान्तः इति वेदस्य अन्तभागः उपनिषद्भाग एव वेदान्तत्वेन ब्रह्मविद्यात्वेन अङ्गीक्रियते वेदानां कर्मप्रतिपादकत्वात् अतत्त्वावेदकत्वम् उच्यते तैः उपनिषत्स्वापि बहवः बह्व्यः उपनिषदः वाक्यानि वर्तन्ते न केवलं बहूनि द्वैतबोधकानि तत्र स्वारस्यं श्रूयताम् उपनिषत्सु प्रथमं प्रख्यातं च आदिमं तावत् ईशावास्योपनिषदिति तत्र आहत्य 18 मन्त्राः वर्तन्ते सा ईशावास्योपनिषत् शुक्लयजुर्वेदः आहत्य 40 अध्यायात्मकः 40 अध्यायेषु अन्तिमः अध्यायः 40 अध्यायः ईशावास्योपनिषत् इत्युच्यते तत्र ईशावास्योपनिषत् आरम्भे भाष्यरचनवेलायां शङ्कराचार्यैः उच्यते 39 अध्यायैः कर्म विस्तारेण प्रतिपादितम् इदानीं ब्रह्मज्ञान अपेक्षूणां ब्रह्मजिज्ञासूनां ब्रह्मविचारः 40 अध्याये क्रियते इति 39 अध्यायेषु ब्रह्मविचारः न कृत एव केवलं कर्मविचारः कृतः ब्रह्मविचारार्थं 40 अध्यायः प्रारभ्यते इति तत्र 18 मन्त्रेषु ततः परं व्याख्यानदशायाम् उच्यते केवलं 7 मन्त्राः ब्रह्मपराः 11 मन्त्राः कर्मपराः इति तत्रापि समग्रो वेदभागः कर्मपरतया तिरस्कृतः यः ब्रह्मपरतया अङ्गीकृतः उपनिषद्भागः तत्रापि 11 मन्त्राः कर्मपराः अज्ञानिनां कृते केवलं 7 मन्त्राः एव ज्ञानिनां कृते ब्रह्मपराः इति एवं वर्तते शङ्कराचार्याणां व्याख्यानरीतिः संस्कृतम् इति अवज्ञातं सत्यं तत् त्यक्तं तस्मात् मध्वाचार्यैः उच्यते नात्र विभागः वेदेषु न विभागः क्रियते सर्वोऽपि वेदः ब्रह्मप्रतिपादकः यो वेदभागः कर्म प्रतिपादयति तदपि अन्ततः ब्रह्म प्रतिपादयति कर्मप्रतिपादनमपि ब्रह्म अवगमार्थमेव न केवलं कर्मार्थं कर्म प्रतिपाद्यते कर्माणि विना ब्रह्मणः जिज्ञासा तथा न तत्तु रामानुजानां मतं रामानुजीयास्तु कर्म साहचर्यं ब्रह्मज्ञानस्य वदन्ति मध्वाचार्याः कर्मसाहित्यं ब्रह्मज्ञानस्य न वदन्ति नान्य तमेव एकं विदित्वा अतिमृत्युमेति नान्यः पन्था अयनाय विद्यते इति ज्ञानमेव केवलं मोक्षसाधनम् इति मध्वाचार्याणां सिद्धान्तः परन्तु ज्ञानार्थं कर्मणा ज्ञानमातनोति ज्ञानार्थं कर्म करणीयं भवति साक्षात् कर्मणः उपयोगो नास्ति परन्तु ज्ञानार्थं चित्तशुद्ध्या ज्ञानं वर्धते अशुद्धं चित्तं न ज्ञानं स्वीकरोति
चित्तशुद्ध्यर्थं सत्कर्म करणीयं भवति। एवं सत्कर्मणां चित्तशुद्धिद्वारा ज्ञानहेतुत्वात् कर्माणि प्रतिपाद्यन्ते वेदेषु। न साक्षात् कर्माणि कर्मार्थं प्रतिपाद्यन्ते किन्तु ब्रह्मार्थमेव इति। तस्मात् सर्वोऽपि वेदभागः ब्रह्मपर एव। तत्र अतत्त्वावेदकः परित्याज्यः इत्येको भागो नास्ति इति। एवं उपनिषत्सु ये भेदप्रतिपादकतया दृश्यन्ते ते भागाः दृश्यमानं व्यवहारे दृश्यमानं भेदम् अनुवदन्ति इति शङ्कराचार्याः वदन्ति। भेदव्यपदेशाच्च अन्यः इति ब्रह्मसूत्रेषु वेदव्यासैरपि एवं व्यवस्था कृता। ब्रह्मसूत्राणि तावत् वेदनिर्णयार्थं प्रवृत्तानि। तत्र भेदव्यपदेशाच्च अन्यः इति पञ्चशाणि सूत्राणि एवं रूपाणि वर्तन्ते। भेदव्यपदेशाच्च इति पञ्चशाणि, भेदव्यपदेशाच्च अन्यः इति स्थित्यदनव्यपदेशाभ्यां स्थित्यदनाभ्यामिति एवं भेदप्रतिपादकानि यानि सूत्राणि वर्तन्ते तानि सर्वाणि भेदप्रतयैव शङ्कराचार्याः व्याख्याय ततः परम् एवं तत्र अभिप्रायं वर्णयन्ति। यद्यपि भेदपरतया श्रुतिः ब्रह्मसूत्रेषु निर्णीता, इयं भेदपरता केवलं व्यावहारिकी व्यवहारे दृष्टा इति अङ्गीक्रियते, न परमार्थं भेदं श्रुतिः प्रतिपादयति। तस्मात् भेदः उपनिषत्सुपि प्रतिपाद्यते, परन्तु व्यावहारिकः भेदः लोकसिद्धः इति केवलम् अनुद्यते इति मध्वाचार्यैः एतदुच्यते। मध्वाचार्यैः इदमुच्यते यत् लोकसिद्धम् अप्रामाणिकं वेदः अनुवदति इति न वक्तुं शक्यते। वेदे यदुच्यते तत्सर्वमपि पारमार्थिकं सत्यमेव। पारमार्थिको वेदः अपारमार्थिको वेदः इति विभागः न युक्तः। यदि एकस्य भागस्य अपारमार्थिकत्वं स्यात् सर्वोपि वेदः गतस्तर्हि एकस्य व्यावहारिकत्वम् अप्रामाण्यम् अतत्त्वावेदकत्वम् अङ्गीक्रियते चेत् वेदस्य गतं प्रामाण्यं सर्वोपि वेदः तथा स्यात्। तस्मात् नैकमपि वाक्यं व्यर्थम् अप्रमाणं भवितुमर्हति। तस्मात् एकार्थतया सर्वेपि वेदाः सङ्गमनीयाः। एतत् सङ्गमनं मध्वाचार्यैः इदं प्रथमतया न कृतं। भागवते अस्य विवरणं दृश्यते। भागवते एकं पद्यं वर्तते, मां विधत्ते अभिधत्ते मां विकल्प्यापोह्य इत्यहम् इत्यस्याः हृदयं साक्षात् नान्यो मद्वेद कश्चन इत्येकं पद्यं। समग्रस्य वेदस्य भगवद्गीतायाम् अन्यत् पद्यं वर्तते, वेदैश्च सर्वैः अहमेव वेद्यः। वेदैश्च सर्वैः न केवलम् उपनिषद्भागैः न केवलं वेदान्तैः किन्तु वेदैश्च सर्वैः अहमेव वेद्यः इति। कथं सर्ववेदप्रतिपाद्यत्वं चतुर्भिः वेदैः साङ्गोपाङ्गैः, तर्हि कथं समग्रस्य वेदस्य ब्रह्मप्रतिपादकत्वं कर्मप्रतिपादकत्वस्य स्फुटं प्रतीयमानत्वात् कथं ब्रह्मप्रतिपादकत्वम् इति जिज्ञासायां तत्र विवरणं भागवते दृश्यते। मां विधत्ते अभिधत्ते मां विकल्प्य अपोह्य इत्यहम् इति। मां विधत्ते इति यत् कर्म विधत्ते, ज्योतिष्ठो मे न स्वर्गकामो यजेता इति कर्मविधायकं वाक्यं दृश्यते। स्ववृष्टिकामः कार्यर्या यजेता इति कर्मविधायकं वाक्यं विधत्ते। तत्र मां विधत्ते इत्याह भागवतं। मां प्रति कर्म विधत्ते, न तु कर्म उद्दिश्य कर्म विधत्ते, मामेव उद्दिश्य मदर्थं कर्म विधत्ते। तस्मात् कर्मप्रतिपादकानि वाक्यान्यपि अन्ततः मत्पर्यवसायिनि। एवं यत्किञ्चित् मत्पर्यवसायिनि मयि पर्यवस्यन्ति इत्यर्थः, मत्पर्यवसायिनि। तथा मां विधत्ते यानि अग्नीन्द्रादि पदानि न तानि अग्निस्तावकानि इन्द्रस्तावकानि वायुस्तावकानि वा सर्वाण्यपि पदानि मां विदधति मां विधत्ते। येन वा पदेन स्तुतिः स्यात्, अग्निसूक्तं वा स्यात् वायुसूक्तं वा स्यात् वर्णसूक्तं वा स्यात्, तत्सर्वमपि सूक्तं माम् अभिधत्ते, मम स्तुतिमेव अभिधत्ते। तथा विकल्प्य अपोह्य इत्यहम्। क्वचित् निषेधः क्रियते, क्वचित् विकल्पः क्रियते। इदं न कलञ्जं भक्षयेत् न सुरां पिबेत् इति निषेधः क्रियते। तदपि निषेधः अपोहः मां प्रत्येव क्रियते। सुरापानं न कर्तव्यम् इत्यत्र न तात्पर्यं, किन्तु सुरापान अकरणपूर्वकं ब्रह्मजिज्ञासायां प्रयतेत इत्येव तत्र तात्पर्यं श्रुतेः इति। सर्वापि श्रुतिः ब्रह्मपर्यवसायिनी इति भागवते व्यवस्था कृता। तस्मात् मध्वाचार्यैः उच्यते अन्यच्च तैः अन्यादृशः सर्वोऽपि वेदभागः ब्रह्मपरतया व्याख्यातुमपि शक्यते। वेदानां त्र्यर्थतां श्रुतिषु वित्त त्रयोर्थाः सर्ववेदेषु दशार्थाः सर्वभारते विष्णोः सहस्रनामापि निरन्तरशतार्थकम् इति पुराणवचनम् उद्धृतं मध्वाचार्यैः। वेदेषु त्रयो अर्थाः सम्भवन्ति, आध्यात्मिकः अर्थः, आधिदैविकः अर्थः, आधिभौतिकः अर्थः इति। सर्वत्र वेदभागे अर्थत्रयं वर्तते इति। आधिभौतिकः
अर्थः अग्निः स्यात्, अधिभूतम् अग्निपरत्वं स्यात्, परन्तु अध्यात्मम् अधिदैवं तस्य भगवत्परत्वम्, एवं सर्वस्यापि वेदस्य अन्ततः भगवत्परत्वं मुखतः प्रतिपादयितुं शक्यते। द्वितीयः विभागः कः? द्वितीयः अर्थः आध्यात्मिकः, आधिदैविकः, आधिभौतिकः इति। आधिभौतिको नाम अग्निः इति दहनः उच्यते। ततः आधिदैविको नाम यज्ञः कश्चन भूमिः, यज्ञः कश्चन भूमिः। सत्यं। तत्र अधिदैविको नाम तत्र या देवता अग्निशब्देन उच्यते सा प्रतिपाद्यते चेत् तत् अधिदैविकम् इत्युच्यते। आधिदैविकम् इति। आध्यात्मम् इति अन्तरात्मनि शरीरस्य अन्तः नियामकतया यो भगवान् वर्तते तत्परतया सर्वेषां वेदानां समन्वये आध्यात्मिकः अर्थः इत्युच्यते। अस्मिन् अर्थे अग्निशब्दः अग्निः सत्यं। तत्र अग्निशब्दनिर्वचनं एवं वर्तते, अत्तिम् अङ्गप्रणेतृताम्, अग्निशब्दोऽयम् अत्तिम् अङ्गप्रणेतृताम्, अग्नित्वम् अत्तिम् अङ्गप्रणेतृताञ्च वक्ति। अङ्गं नयतीति अग्निः, अङ्गागनेत्रताम्, अगं नयतीति अग्निः, अङ्गं नयतीति अग्निः, अङ्गानि नियमयतीति अग्निः। तस्मात् अन्तरात्मा यः अस्मदङ्गानि नियमयति नयति सः अग्निरित्युच्यते। तथा सर्वे वेदशब्दाः एवं व्याख्यायन्ते, पर्यवस्यन्ति इति सर्वे एकार्थकाः। अयं न मध्वाचार्याणां केवलं वादः, परन्तु सर्वेषां वैदिकानाम् अयं वादः यत् यास्कोपि एवमाह। शौनकः वेदानुक्रमणिकां यो विरचयामास बृहद्देवताञ्च पुरा, शौनकः ऋषिः सः एक एव वा महानात्मा देवता, सर्वेषां मन्त्राणाम् एक एव वा महानात्मा देवता इति तत्परतया सर्वे शब्दाः नेयाः इति। एवं बहोः प्राक् पुरातनात् कालात् अयं वेदसम्प्रदायः सर्वे शब्दाः एकं महान्तमात्मानं प्रतिपादयन्ति इति। तस्मात् स एव पन्थाः अस्माभिराद्रियते इत्युच्यते मध्वाचार्यैः। सर्वेषां वेदानाम् एकार्थत्वं, सर्वेषां वेदानाम् एकार्थत्वम् अस्तु, सर्वेषां शब्दानाम् एकार्थत्वम् इति नैव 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 एकार्थत्वं न, तत्र प्रवृत्तिनिमित्तम् अन्यदन्यद् वर्तते। नैव नैव सर्वेषां शब्दानाम् एकार्थत्वं नाम एकस्मिन् विशेष्ये पर्यवसानं, तत्र विशेषणानि यानि प्रतिपाद्यानि तानि भिन्नानि, धर्माः भिन्नाः, धर्मी एकः एकः सत्यं धर्मी आध्यात्मिके नैव, अन्येषु स्तरेषु धर्मिणोऽपि अन्ये एव। इदानीम् उच्यते अग्निसूक्तं, नैव तथा नैव नैव अग्निसूक्तं वर्तते, सत्यम् उच्यते तथा नैव उच्यते। इदानीम् उच्यते अधिभूतिके आधिभूतिके अर्थे अग्निः इत्यस्य अग्निः इत्येव अर्थः, ज्वलनः इति। वायुः इत्यस्य पवनः इत्येव अर्थः। तत्र वाच्यः धर्मी भिन्नः, न केवलं धर्माः किन्तु धर्मिणोऽपि भिन्नाः। अस्मिन् आध्यात्मिके अर्थे केवलम् अग्निः इत्यत्र अङ्गनेतृत्वं धर्मः भिन्नः। वायुः इत्यत्र वाति इति वायुः, वाति इत्यत्र वागतिगन्धनयोः, जानाति इति वायुः, व्येति इति वायुः, एवं धर्मः भिन्नः, परन्तु वायुशब्दस्य प्रतिपाद्यम् अग्निशब्दस्य प्रतिपाद्यं च एकमेव वस्तु परं ब्रह्म। एवं विशेष्यम् एकमेव, विशेषणानि भिन्नानि। अन्येषु अर्थेषु विशेष्यानि च भिन्नानि, विशेषणानि च भिन्नानि। एवं वक्तव्यं सर्वे शब्दाः एकम् अर्थं बोधयन्ति, एकं विशेष्यं बोधयन्ति। तत्र गुणाः अन्ये अन्ये प्रतिपाद्यन्ते, तस्य विशेष्यस्य धर्माः अन्ये अन्ये गुणाः प्रतिपाद्यन्ते। अधिदैविकस्थले नैव नैव अधिदैविकस्थलेपि तत्तद्देवता प्रतिपाद्यते। अग्निः वायुः इति ये देवताविशेषाः वर्तन्ते, इन्द्रः इति इन्द्र एव उच्यते, कश्चन इन्द्रनामा देवः। अग्निरिति कस्यापि देवस्य प्राधान्यम् अङ्गीकर्तव्यं, सत्यं कस्यचन देवस्य प्राधान्यं वर्तते, तदङ्गतया इतरेषां देवानां तत्र प्रवेशः इत्यपि सत्यं, परन्तु ते देवाः अपि तत्र प्रतिपाद्यन्ते। आध्यात्मिके अर्थे अन्येषां प्रतिपादनमेव नास्ति, सर्वेपि शब्दाः एकमेव महापुरुषं प्रतिपादयन्ति, अमुख्यतयापि अन्येषां प्रतिपादनं नास्ति।
एवं तथा च अग्निं यज्ञो नाम जीवनमेव यज्ञः जीवनमेव यज्ञः तत्र अग्निर्नाम अन्तर्नियामकः भगवानेव अग्निः तदाराधनमेव यज्ञः यत् जीवने आदितः अन्तपर्यन्तं यावज्जीवं यद् आराधनं क्रियते तदेव यज्ञः तत्र होमः इत्युच्यते किल आह्वानं होमः भगवदाह्वानं भगवत्प्रवणता मनसः होमः इत्युच्यते एवम् आध्यात्मिको अर्थः वेदानां तथा यद् घृतम् इति वर्तते आहुत्यर्थं यद् घृतं निक्षिप्यते घृतम् इति स्नेहः भगवत्प्रीतिः भगवद्भक्तिः घृतमित्युच्यते एवम् आध्यात्मिको अर्थः एवं सर्वोऽपि वेदः आध्यात्मिकतया भगवत् उपासनापरः तत्र कर्म न प्रतिपाद्यते एव तस्मिन् अर्थे इत्युच्यते इदं वेदत्रैविध्यं शङ्कराचार्य अभिमता सत्यत्रैविध्यात् किं विद्यते सत्यत्रैविध्यात् विद्यते नैव तत्र सत्यत्रैविध्यं नाम एकस्य पारमार्थिकत्वम् अपरस्य द्वयस्य अपारमार्थिकत्वम् अत्र तु अपारमार्थिकत्वं न क्वापि वर्तते अर्थत्रैविध्येपि अपारमार्थिकत्वशङ्कैव नास्ति वेदस्य परमसत्यस्य त्रैविध्यम् अङ्गीक्रियते नैव अर्थत्रैविध्यं नाम मुख्यत्वम् अमुख्यत्वं च न पारमार्थिकत्वम् अपारमार्थिकत्वं च मुख्यम् अमुख्यं वर्तते वर्तते अमुख्यमपि सत्यम् अमुख्योपि अर्थः सत्य एव तेषां पक्षे अमुख्यः अर्थः इति नास्ति एव असत्यः सत्यः इति द्वावेव प्रकारौ इदानीम् अग्निपरतया यो अर्थः क्रियते स तु नासत्यः अग्निरिति देवता वर्तते ज्वलनोपि वर्तते तत्परतापि वर्तते परन्तु मुख्यतः तत्र द्विविधमुच्यते तात्पर्यं महातात्पर्यम् इति महातात्पर्यं परमात्मनि अवान्तरतात्पर्यम् इतरत्र इति उभयमपि सत्यं शङ्कराचार्येणापि एवं वक्तुं शक्यते नैव तथा नोच्यते सत्यं द्विविधं नैव सत्यद्वैविध्यं तैः नोच्यते सत्यद्वैविध्यं नाम अतत्त्वावेदकमिति उच्यते किल केवलं सत्यद्वैविध्यं शब्देन उच्यते वस्तुतः न सत्यं तत् किन्तु सत्यत्वेन व्यवह्रियते अत्र तु तथा न वस्तुत एव सत्यम् अमुख्यं यतः पराधीनं सत्यम् अपराधीनं सत्यम् इति अमुख्यं सत्यमिति इत्युक्त्वा इदं परमार्थिकं सत्यं न पारमार्थिकमेव कुतो न अस्वतन्त्रं सत्यम् इत्येव प्रविशि अस्वतन्त्रं सत्यमित्येव किल अपारमार्थिकं कथं भवति परमार्थिकमिति मम अस्तित्वं शब्दोऽपि एवं बोधयति वा नैव तत्र एवं विवक्षा नैव यदर्थं सर्वं क्रियते तन्मुख्यम् अन्यदमुख्यं स्यात् असत्यं न भवति द्वयमपि सत्यम् एकं तु मुख्यम् अन्यत् अमुख्यं तदधीनमित्येतत् स्यात् जगत् सत्यं परन्तु भगवदधीनं सत्यमित्युच्यते किल नैव केवलं एतादृशं शब्दमात्रे विशेषो न कल्पनायामपि विशेषो वर्तते सत्ता अङ्गीक्रियते चेत् किमपि उच्यतां जगत् असत्यमित्युच्यतां न दोषः शब्देन विरोधः परन्तु तत्र विवक्षा कीदृशी इति मुख्यं जगत् असत्यमित्यप्युच्यतां यतः भगवदधीनतया अस्य अस्तित्वं स्वतन्त्रतया अस्तित्वं नास्ति इत्यर्थे असत्यमित्युच्यते चेत् असत्यमित्युच्यतां न दोषः न शब्दे कलहः अस्माभिः परन्तु भवतां विवक्षा कीदृशी जगत् नास्त्येव भगवन्तं विना सत्तैव नास्ति इत्युच्यते तथा नोच्यताम् इति तावत् मयि प्रायशः मया प्रायशः शङ्करवादः द्वैतवाद सदृशः इति जिज्ञासा अस्ति नैव शङ्करवादः बहुत्र द्वैतवादसदृशः आदितः यत् शङ्कराचार्यः अवदत् तत्र द्वैतवादस्य तदीयवादस्य च विरोधः महान् अतीव अल्पः वर्तते ततः परं या व्याख्यापरम्पराः अभिवृद्धाः वर्तन्ते तेन विरोधः महान् आसीत् मूलतः शङ्कराचार्येण यदुक्तं तत्तु द्वैतवादेन अतीव साम्यं लभते तत् सत्यम् इदं किमर्थं शङ्कराचार्यैः पञ्चरात्रप्रामाण्यं निराकृतं ब्रह्मसूत्रेषु पञ्चरात्राणां प्रामाण्यं नास्ति इति पञ्चरात्रमिति वैष्णवागमः पञ्चरात्रप्रामाण्यनिराकरणार्थं महता प्रबन्धेन प्रयतितं तत्र तावत् पञ्चरात्राणां बहुशः प्रामाण्यं स्वीकृत्य एकस्मिन्नेव अंशे अप्रामाण्यं तेन उच्यते
पञ्चरात्रे यद् विष्णोः पारम्यमुक्तं विष्णु आराधनेनैव जीवस्य बन्धान् निवृत्तिः इति यदुक्तं तत्सर्वम् अस्माभिः अभ्युपगम्यते श्रुतिस्मृतिसम्मतत्वात् तस्य अर्थस्य इति शङ्कराचार्यैः मुखतः तत्र उक्तं। यस्य अप्रामाण्याय अधिकरणम् आरब्धं तस्मिन्नेव प्रकरणे महता प्रबन्धेन तस्य प्रामाण्यं समर्थितम्। एवं सर्वत्रापि उत्पत्त्यसम्भवादिति एकं सूत्रं वर्तते ब्रह्मसूत्रेषु। बौद्धानां खण्डनावसरे नासतो अदृष्टत्वात् इति अपरं सूत्रं। तत्र जगतः असत्वं न सम्भवति, असतः प्रतीतिः न सम्भवति, यतः इदं सत्यत्वेन प्रतीयते तस्मात् जगत् सदित्येव अङ्गीकर्तव्यम्, असत् जगदिति न वक्तुं बौद्धैः शक्यते इति तत्र तैः साधितं। वस्तुतः इदं स्वसिद्धान्तविरुद्धम्। एवं भाति। एवं बहुषु स्थलेषु शङ्कराचार्याः भेदवादिन इव भासन्ते। तदनुसारिभिस्तु महान् न विरोधः। सत्यं सत्यं महदन्तरं निष्पादितं। ततः परं शङ्कराचार्यैः मूलतः शङ्कराचार्यैः उक्तः यो वादः स तु परन्तु एतावत् सत्यं जीवब्रह्मणोः भेदो नास्ति इत्येतावत् शङ्कराचार्याणां मौलिकसिद्धान्तः अस्ति इति माध्वानाम्। अयं तावत् भेदः मौलिकः, तत्र साम्यं नास्त्येव, अपरत्र नातीव विरोधः, साम्यमपि बहुत्र वर्तते। इदानीं तस्मात् वेदस्य ऐकार्थ्यसाधनार्थम् अहमस्मि इत्यादीनि पदानि, अन्यच्च अभिमानिव्यपदेशस्तु विशेषानुगतिभ्याम् इत्येकं ब्रह्मसूत्रं। तत्र एवं वेद बादरायणेन व्यवस्थापितम् अभिमानिव्यपदेशस्तु विशेषानुगतिभ्याम् इति। वेदेषु मुख्यः अर्थः अभिमानी इति, इयं वैदिकी व्यवस्था। इदानीं मृदब्रवीत् इति श्रुतिः वर्तते, आपो अब्रुवन् इति वेदे वर्तते। कथं मृत् ब्रूयात्, कथम् आपः ब्रूयुः, आपो अब्रुवन् मृदब्रवीत् इत्याशङ्कायां तत्र उच्यते अभिमानिव्यपदेशस्तु विशेष अनुगतिभ्याम् इति। सर्वत्रापि वेदेषु अभिमानिव्यपदेशः क्रियते, तस्मात् तत्र अर्थभ्रान्तिः न क्रियताम् इति। मृदभिमानिनी देवता मृच्छब्देन उच्यते, अबभिमानिनी देवता अपशब्देन उच्यते इति। एवं सर्वत्रापि देवताव्यपदेशः न तु भौतिकवस्तुव्यपदेशः वेदेषु क्रियते इति। सत्यं एवं सर्वत्रापि तत्तद्देवता उच्यते वेदेषु, अयं वेदसम्प्रदायः इति। एवम् अत्रापि मध्वाचार्यैः उच्यते अहम् इत्यस्य अयमप्यर्थः इति। यः मदन्तर्यामी सः भगवान् अहमित्युच्यते, अहं शब्दस्य अयमप्यर्थः इति। मदन्तर्यामी भगवान् अहमित्युच्यते। इदानीम् अपरञ्च मीमांसारीत्या यत्तु नास्माकं सम्मतं तत्तु तत्त्वनिर्णये भवता अधिगतं, कार्यान्वयित्वम् अस्माभिः कार्यतावादः निराक्रियते। कार्यान्वयित्वं वेदानाम् अस्माभिः नाङ्गीक्रियते। अस्माभिः वेदान्तिभिः कैरपि शङ्कराचार्यैरपि नाङ्गीक्रियते, रामानुजाचार्यैरपि नाङ्गीक्रियते, परन्तु मीमांसकैः वेदानां कार्यान्वयित्वम् अङ्गीक्रियते। इदानीं ब्रह्मप्रतिपादकानां वाक्यानां कथं कार्यान्वयः मीमांसकरीत्या विचार्यते। ब्रह्माहमस्मि इत्येतद् वाक्यं कथं कार्यतां बोधयति। कार्यताबोधनाभावे तस्य पर्यवसानमेव नास्ति, अनन्वितं वाक्यं भवति। कार्यान्वयेनैव वाक्यानाम् आकाङ्क्षापूर्तिः इति मीमांसकानां नयः। तस्मिन् पक्षे ब्रह्माहमस्मि इत्यस्य ब्रह्म अहमस्मि इति उपासीता इति अध्याहारेण वाक्ययोजना कर्तव्या। उपासीता इति कार्यं मध्याहृत्य ब्रह्म अहमस्मि, जीवः ब्रह्म अहम् अस्मि इति उपासीता इति। तर्हि किं परिवसितं स्यात्? अहं ब्रह्मास्मीति उपासीत, जीवः अहं ब्रह्मास्मीत्युपासीत इति। तत्र जीवः ब्रह्म उपासीत इति विध्यर्थः। कथम् उपासीत? सत्यं, जीवः ब्रह्म उपासीत इति विधिः। कथम् उपासीत? अहम् अस्मि इत्युपासीत इति। अहम् अस्मि इत्युपासीत इत्यस्य कोऽर्थः इदानीं विचार्यते। गरुडोऽहमस्मि इति ध्यानं कर्तव्यम् इति शास्त्रेषु उच्यते। गरुडोऽहमस्मि इति उपासनवेलायाम् आत्मानं गरुडं ध्यायेत् इति। आत्मानं गरुडं ध्यायेत् इत्यस्य कोऽर्थः? आत्मानं गरुडं ध्यायेत् इत्यस्य यथा विष्णुः गरुडवाहनः श्रुतौ पुराणेषु पठ्यते,
यथा गरुडः विष्णोः वाहकः गरुडस्य उपरि यथा विष्णुः अवतिष्ठते एवम् आत्मनि भगवान् वर्तते अहं भगवतः वाहनं मयि भगवान् वर्तते इत्यनुसन्धानमेव आत्मनि गरुडत्वानुसन्धानं नाम अहं गरुडः भगवतो वाहकोऽहं मयि भगवान् तिष्ठति इत्यनुसन्धानमेव आत्मनि गरुडत्वानुसन्धानं यथा गरुडोऽहमस्मि इति ध्यायेत् आत्मानं गरुडं ध्यायेत् इति वाक्यस्य न हि गरुडेन अभेदध्यानमर्थः किन्तु गरुडवत् अहमपि भगवतो धारकः इति यथा अर्थः तद्वत् अहमस्मि इत्यत्रापि अहं भगवतः धारकोऽस्मि मयि भगवान् वर्तते इत्येव अर्थं सादृश्येन आश्रयत्वेन च अर्थः परिवस्यति न हि अभेदं सः बोधयितुं शक्नोति विरुद्धत्वात् इति उच्यते अनुसन्धानम् इत्युक्त्वा सम्प्रत्ययः एवं ब्रह्माहमस्मि इत्यस्य यथा तत्त्वमसि इत्यत्र महाभाष्योक्तरीत्या तात्स्थ्यात् तद्धर्म्यात् अन्ये अर्थाः उक्ताः विभक्तिव्यत्ययेन एवमत्रापि मयि ब्रह्मा अहं ब्रह्मणि अस्मि अहं ब्रह्मास्मि इत्यस्य अहं ब्रह्मणि अस्मि इति विभक्तिविपरिणामेन अर्थः कर्तुं शक्यते विभक्तिविपरिणामेन वा तात्स्थ्ये लक्षणया वा तत्त्वमसि इत्यत्र ये ये प्रकाराः उक्ताः ते सर्वे अत्रापि अन्वेतुं शक्यन्ते तथापि अर्थः कर्तुं शक्यते ततः परं तादर्थ्ये लक्षणा इत्येकं वर्तते तादर्थ्ये लक्षणा इति तादर्थ्ये लक्षणा यथा एवमुच्यते अग्निष्टोमः कल्पः इति अग्निष्टोमः कल्पः इति प्रयोगः वर्तते अग्निष्टोमः कल्पो नाम अग्निष्टोमार्थः कल्पः इत्यर्थः अग्निष्टोम यागार्थं यो विधिः उच्यते स विधिः अग्निष्टोमविधिः इत्युच्यते अग्निष्टोमः विधिः नाम अग्निष्टोमार्थः विधिः इत्यर्थः एवम् अहं ब्रह्मा इत्यस्य अहं ब्रह्मार्थः अग्निष्टोमार्थः विधीयते यथा तद्वत् अहं ब्रह्मार्थः अस्मि इत्यपि व्याख्यानं क्रियेत यस्य कृते अहम् अस्मि तद् ब्रह्म अथवा इदानीम् अन्यद् दृष्टान्तान्तरम् उच्यते सर्वम् अर्थं तु पूर्वम् उक्तमेव अर्थं विवरीतुं एते दृष्टान्ताः दीयन्ते अन्यच्च दृष्टान्तान्तरं महाभाष्ये दृश्यते तदस्य ब्रह्मचर्यम् इति पाणिनीयसूत्रे इदम् उदाहरणं दत्तं महाभाष्यकारेण महानाम्नीः चरति महानाम्निकः इति महानाम्नीः चरति महानाम्निकः इति कश्चन पुरोहितः उच्यते महानाम्नी इति वेदे कश्चन मन्त्रभागः महानाम्नी मन्त्रः इति पठ्यते तन्मन्त्रपठनेन किञ्चित् व्रतम् आचरणीयं वर्तते तत् महानाम्नी व्रतम् इत्युच्यते तादृशमहानाम्नी व्रतं यः आचरति सः महानाम्नीकः इत्युच्यते इदानीं महानाम्नी व्रतम् इति तस्य कथं नाम तस्य व्रतस्य महानाम्नी व्रतम् इति कथं नाम महानाम्नी इति मन्त्रस्य नाम व्रतस्य कथं महानाम्नी इति नाम तदानीं महाभाष्यकारेण उच्यते महानाम्नी सहचरितं व्रतं महानाम्नी व्रतम् इति यद्व्रतं महानाम्नी मन्त्रेण सहैव क्रियते तद् व्रतमपि महानाम्नी शब्देन उच्यते इति साहचर्यात् अभेदव्यपदेशः तद्वत् ब्रह्म सहचरितः अहमस्मि इत्यर्थेपि एवं प्रयोगः सम्भवति अपि च इदानीम् अन्यद्वर्तते ब्रह्मसूत्रे एकं सूत्रं वर्तते ब्रह्मदृष्टिः उत्कर्षादिति ब्रह्मदृष्टिः उत्कर्षादिति इत्यत्र को न्यायः अनुसृतः भगवती ब्रह्मदृष्टिः कार्या सूत्रस्य अयमर्थः भगवती परमात्मनि ब्रह्मणि ब्रह्मदृष्टिः कार्या ब्रह्मदृष्टिकरणं नाम उच्यते उत्कर्षादिति ब्रह्मशब्दस्य उत्कर्षवाचित्वादित्यर्थः ब्रह्मशब्दार्थः उत्कर्षः बृहिवृद्धौ यत् उत्कृष्टं यत् वृद्धं यत् सर्वतो अधिकं तद् ब्रह्मशब्देन उच्यते तस्मात् भगवती ब्रह्मदृष्टिः कार्या नाम उत्कर्षदृष्टिः कार्या भगवान् सर्वतोपि उत्कृष्टः अधिकः इति तस्मिन् आधिक्यबुद्धिः करणीया इति पूर्णत्वं पूर्णत्वं एवं सदा एवं ध्यातव्यम् इति तर्हि ब्रह्मशब्दस्य पूर्णत्वम् उत्कर्षः अर्थः तथा च अहं ब्रह्मास्मि इत्यस्य इदानीं ब्रह्मशब्दस्य यौगिको अर्थः कः तर्हि ब्रह्म इत्यस्य पूर्णः इत्यर्थः ब्रह्मशब्दस्य पूर्णत्वम् अर्थः अहं ब्रह्मास्मि इत्यस्य अहं पूर्णोऽस्मि इत्यर्थः
न केनाप्यभेदः प्रतिपाद्यते अस्मिन् मन्त्रे। मम पदं तत्र विशेषणताम् आपाद्यते। विशेषणतया केवलं विशेषणं बोध्यते, न किमपि विशेष्यं तत्र बोध्यते। ब्रह्मशब्दस्य पूर्णत्वम् अर्थः। अहं ब्रह्मास्मि इत्यस्य इदानीं तत्र प्रमाणान्तरमपि वर्तते। ब्रह्माणि जीवाः सर्वेपि परब्रह्माणि मुक्तिगाः इति पुराणेषु पठ्यते। ब्रह्माणि जीवाः सर्वेपि जीवाः ब्रह्मशब्देन उच्यन्ते इति। तत्र धातुपाठः वर्तते, न भीमसेनधातुपाठः, पाणिनीये धातुपाठे अयं न पठ्यते। बृह जाति जीव कमलासन शब्दराशिषु इति धातुः। बृहधातुः जातिं वाचयति, जातिं वदति। ब्राह्मण्यं, ब्रह्मशब्दस्य ब्राह्मण्य जातिः इत्यर्थः। तथा जीवं वदति, ब्रह्म इत्यस्य जीवः इत्यर्थः। जाति जीव कमलासन, ब्रह्म इत्यस्य चतुर्मुखः ब्रह्म इति। तथा शब्दराशिषु ब्रह्म इत्यस्य वेदः इत्यर्थः, शब्दराशिः इति। एवं ब्रह्मशब्दस्य जीववाचित्वं धातुपाठे एव मुखतः पठितं। तस्मात् यः पूर्णः जीवः सः ब्रह्मशब्देन उच्यते। ब्रह्मशब्दस्य अयम् अर्थः धातुपाठे एव पठितः, न बलात् क्रियते, नापि विशेषणमात्रपर्यवसायित्वं। तस्मात् अहं ब्रह्मास्मि इत्यस्य अहं शास्त्राध्ययनेन ब्रह्मजिज्ञासया पूर्णः अस्मि, परिपूर्णोऽस्मि, ज्ञानेन भगवदनुग्रहेण च अहं पूर्णोऽस्मि इत्यर्थः। अयमेको अर्थः। एवं तत्त्वमसि इत्यत्र यथा सुपांसु इत्युक्तं तद्वत् ब्रह्मशब्दस्य षष्ठ्यर्थकरणे अहं ब्रह्मणः अस्मि, ब्रह्मणः भृत्यः अस्मि इत्यर्थः। सः मम स्वामी, अहं तद्भृत्यः अस्मि इत्यर्थः। एवं अनेके अर्थाः यथा सम्भवं तत्त्वमसि इत्यत्र यथा सर्वं खलिदं ब्रह्म इत्यत्र यथा तद्वत् अत्रापि 20 अर्थाः अन्यान्यया विधया वक्तुं शक्यन्ते। परन्तु मुख्यतः एतावत् तात्पर्यम् अर्थाः 20 सन्तु वा मा वा भूवन्, परन्तु अस्य अभेदपरत्वं वक्तुं न शक्यते पूर्वोत्तरविरोधात्। यथा कथञ्चित् भेदपरत्वं वक्तव्यम्। एते विधाः भेदपरत्वे वक्तुं शक्यन्ते। कस्तावदर्थः भवतो रोचते स तावत् अङ्गीक्रियते। तत्र अभेदपरत्वं किञ्चित् प्रतिबन्धकम् उच्यते। अभेदपरत्वे बाधकं, तस्मात् भेदपरता अवश्यम् अभ्युपेया। अन्येषां सम्भवे यदि उच्यते तत् न अभिप्रायबाधकं। न अन्येषां सम्भवे, अन्येषां सम्भवे सति अभेदबोधकत्वमपि सम्भवेत्। सत्यं नैव अभेदबोधकत्वं बाधितं यतः पूर्वोत्तरविरुद्धम् इति आदौ उक्तम्। अभेदबोधकत्वं न सम्भवति इति पूर्वं तावत् स्थापितं। श्रुतीनाम् अभेदबोधकत्वं पूर्वोत्तरव्याहतत्वात् न सम्भवति इति आदौ तावत् स्थितं। तस्मात् अभेद सत्यं श्रुतीनाम् ऐकार्थ्याय अभेदपरत्वं न वक्तव्यम् इति आदौ अवसितं। तर्हि भेदपरतया व्याख्येयः सः। श्रुतिः अन्यत्र न किमपि प्रतिबन्धकम् अस्ति एव वर्तते। श्रुतिः परस्परं व्याहता भवति एको दोषः अभेदपरतया प्रतिपादने। ततः परं प्रमाणान्तरविरोधोऽपि वर्तते किल, न केनापि प्रमाणेन संवादोऽस्ति। अभेदः सर्वप्रमाणेन विरुद्धः, न प्रत्यक्षेण अयम् अभेदः साधितुं शक्यते, नानुमानेन न श्रुत्या। यः एवं भाष्येत स मूढः स्यात्। नैव स एव प्रष्टव्यः, किं भवान् एवं मूढः आसीत्, एतावत् प्रज्ञां दधदपि भवान् किम् एवं मूढ एव व्याकरोषि इति स तावत् प्रष्टव्यः। एतेषां मध्वाचार्यैः तु भगते उक्तम् इदम् उन्मत्तप्रलपितम् इति। व्याकरणरीत्यानुसारेण एतानि वाक्यानि अभेद एतेषां वाक्यानाम् अभेदबोधकत्वं न निराकर्तुं शक्यते। व्याकरणरीत्या न निराकर्तुं शक्यते सत्यं, परन्तु व्याकरणं न अर्थनिर्णायकं सर्वत्र, प्रकरणम् अर्थनिर्णायकं। व्याकरणरीत्या एतेषां वाक्यानाम् अभेदपरतयापि अर्थशाब्दबोधः कर्तुं शक्यते। तस्मात् व्याकरणबाधात् अयम् अर्थः इति न, परन्तु श्रुतीनां परस्परम् अविरोधाय इतरप्रमाणैः अविरोधाय च कश्चन अविरुद्धः सर्वप्रमाणसम्मतः अर्थः श्रुतीनां करणीयः। तादृशः अर्थः अयं सम्भवति इत्येतावत्। एवं श्रुति अनुसारिणां प्राचीनानां ग्रन्थानां च एतेन साङ्गत्यं भवति, सङ्गतानि भवन्ति अन्यानि प्रमाणानि। एतयोः उद्धृतयोः वाक्ययोः
उद्भवः आत्मानं गरुडं ध्यायेदिति तन्मूलम् अनुव्याख्याने अस्ति इति भाति दृष्ट्वा वदामि अयन्तु अच्युतोऽहम् अनन्तोऽहम् इति एतद्वाक्यं इदं कुत्रत्यमिति न ज्ञायते अद्वैतप्रलापाः इति उच्यते एभिः अद्वैतिभिः कुत्र उक्तम् इति न स्मरामि अच्युतोऽहम् अनन्तोऽहं पुराणेषु एतादृशं वचनं वर्तते परन्तु पुराणाद् उद्धृतं वा अद्वैतिग्रन्थाद् उद्धृतं वा इति न ज्ञायते इदानीं स्पष्टं भाल्लवेयश्रुतिः इति एका श्रुतिः मध्वाचार्यैः उदाहृता या इदानीं नोपलभ्यते तत्र एवं स्पष्टं वचनं वर्तते सत्यं भिदा सत्यं भिदा सत्यं भिदा मैवारुवण्यो मैवारुवण्यो मैवारुवण्यः सत्यः आत्मा सत्यो जीवः सत्यं भिदा मैवारुवण्यः इति स्पष्टं भेदस्य जीवपरमात्मनोः भेदं स्पष्टं प्रतिपादयन्ती श्रुतिः भाल्लवेयश्रुतिः यतः श्रूयते तदनुसारेण सर्वाः श्रुतयः व्याख्यायन्ते कीदृशी श्रुतिः स्यात् वेदशाखानां भाल्लवेयशाखा इति वर्तते श्रूयते भाल्लवेयशाखा इति एका शाखा तु श्रूयते परन्तु भाल्लवेयीनां शाखा वा तस्य वेदस्य शाखा इति विचारणीयं परन्तु भाल्लवेयिनः इति ऋषिविशेषः भाल्लवेयिनः इति केचन ऋषयः यथा कठाः कमठाः एवं भाल्लवेयिनः इति केचन ऋषिविशेषाः श्रूयन्ते चरकाः तेषां शाखा अस्ति इति श्रूयते परन्तु इदानीं नोपलभ्यते एते मध्वाचार्यैः तद्वचनम् उद्धृतं कुतः उपलब्धं तेषाम् इति न ज्ञायते तत्काले उपलब्धिः स्यात् इदानीं तस्मात् अहं ब्रह्मास्मि इति सर्वं खलु इदमिति तत्त्वमसि इति श्रुतित्रयं भेदपरतया निर्णीतम् इदानीं तैत्तिरीये अन्या श्रुतिः श्रूयते अत्र स्पष्टम् अवगम्यते भेदः श्रुतितात्पर्यम् इति स यश्चायं पुरुषे यश्चासावादित्ये स एकः इति इमानि वाक्यानि स्वाभिप्राय पोषणार्थम् उदाहृतानि सत्यं स यश्चायं पुरुषे यश्चासौ आदित्ये स एकः यः जीवे वर्तते यः सूर्ये वर्तते उभयोरपि अन्तःस्थित्वा नियामकः एक एव आत्मा तस्मात् जीवान्तः सूर्यान्तश्च वर्तमानः अन्यः पुरुषः कश्चन वर्तते स परमात्मा इति स्फुटम् अस्यां श्रुतौ अवगम्यते इति जीवस्य आधारत्वं जीवे परमात्मनः स्थितिः अधेयत्वं स्फुटं प्रतिपादयन्ती श्रुतिः अस्ति इति अन्तर्यामी परते एव सर्वासां श्रुतीनां सङ्गमनं क्रियेत इति तद्भवतु अन्यः कश्चन श्रुतिभागः वर्तते तत्र एवमुच्यते ब्रह्मैव सन् ब्रह्माप्येति इत्युच्यते अत्र स्फुटमुच्यते ब्रह्मैव सन् ब्रह्माप्येति अप्येति नाम अप्येव नाम प्रवेशः अपि येति इणुगतौ इणुगतौ इति धातुः अपगच्छति नैव अप्येति इत्यस्य अर्थद्वयं वर्तते अप्येति इत्यस्य लीयते इत्यर्थः अप्येव नाम लयः प्रवेशेन तदन्तः प्रविश्य तत्रैव लीनता अप्येव नाम तत्रैव लीयते इत्यर्थः ब्रह्मैव सन् ब्रह्म अप्येति ब्रह्म प्रविशति इत्यर्थः ब्रह्म प्रविश्य तत्र लीयते इत्यर्थः इदानीं ब्रह्म भूत्वा ब्रह्मैव भूत्वा ब्रह्म प्रविशति इत्युच्यते अत्र स्पष्टं अभेदः प्रतिपाद्यते कथम् अभेदः ब्रह्मैव सन् स्वयं ब्रह्मैव भूत्वा ब्रह्म प्रविशति इत्युच्यते तत्र नैव ब्रह्मैव सन् इत्यत्र ब्रह्म अभेदः प्रतिपाद्यते चेत् एवं बाधकं वर्तते अत्र अद्वैतिनाम् इयं प्रक्रिया कर्तृकर्मविरोधः इति तेषां प्रक्रिया कर्तृत्वं कर्मत्वञ्च एकनिष्ठं न भवति इदानीं ब्रह्म अप्येति कः जीवः ब्रह्मैव भूत्वा कम् अप्येति ब्रह्म अप्येति कर्मत्वमपि ब्रह्मणः कर्तृत्वमपि ब्रह्मणः यदि जीवः ब्रह्म च एकीभूतौ एकस्यैव कर्तृत्वं कर्मत्वञ्च अस्मिन् वाक्ये प्रतिपाद्यते इति स्यात् यत् अद्वैतिनामेव मते असम्मतं
जीवः जीवं प्रविशति इति वक्तुं शक्यते वा? ब्रह्म अप्येति इति ब्रह्म इति द्वितीया कर्मत्वं ब्रवीति। कथं स्वस्यैव स्वं प्रति कर्मत्वं? तस्मात् ब्रह्म यः अप्येति सः ब्रह्मणो अन्यः। तर्हि ब्रह्मैव सन् इत्युच्यते किल? आत्मनेपदं तत्र आश्रयणीयम्। आत्मनेपदम् आश्रीयतां, ततश्च कोऽर्थः सम्पद्यते? यत् क्रियते तत् स्वार्थं क्रियते। स्वार्थं सत्यं। तत्र कर्ता कर्म च। कथं कर्ता कर्म च? कर्ता कर्म च एक एव स्यात् मध्वसिद्धान्ते। यतः अहं मां जानामि इति कर्तकर्मणोः एकस्मिन् स्थितिः सम्भवति इति मध्वाचार्यैः उक्तम्। अहं मां जानामि, अहं मां क्षालयामि। सत्यं। तत्र भवति प्रयोगः वर्तते, कर्तृकर्मणोः विरोधो नास्ति इति अयं मध्वाचार्याणां सिद्धान्तः। एवं परन्तु अद्वैतिभिः इदानीम् अद्वैतिनः प्रति उच्यन्ते, अयि भोः भवद्भिः कर्तृकर्मणोः विरोधः उच्यते, ब्रह्मैव सन् ब्रह्माप्येति इति एकस्मिन्नेव कर्तृत्वं कर्मत्वं च उच्यते, कथम् उच्यते इति तान् प्रत्येव आक्षेपः। अस्मद्रीत्या एतादृशः आक्षेपः न सम्भवति, परन्तु तत्र भेदपरतया एवं व्याख्यानं कर्तुं शक्यते। ब्रह्मैव सन्, ब्रह्मशब्दस्य पूर्वमुक्तं पूर्णत्वमर्थः ब्रह्माणि जीवाः सर्वेपि, पूर्णो जीवोऽपि ब्रह्मशब्देन उच्यते। जीव एव सन् जीवभावम् अविवहायैव परं ब्रह्म अप्येति इत्येव श्रुतिर्भवति। तस्मात् तत्रापि अभेदाशङ्का नास्ति, तद्भवतु। अन्या श्रुतिर्वर्तते, स योः वै तत्परमं ब्रह्मवेद ब्रह्मैव भवति। कस्मात् उद्धृतम् इदम् अथर्वणोपनिषदस्ति। स योः वै तत्परमं ब्रह्मवेद ब्रह्मैव भवति इति। परमं ब्रह्म यः वेद सः ब्रह्मैव भवति इत्युच्यते। अत्र स्फुटं ब्रह्मस्वरूपत्वापत्तिः जीवस्य प्रतिपाद्यते। तर्हि उच्यते नैव, अत्रापि नोच्यते, यतः तत्र पदानि परिशील्यन्तां। यः परमं ब्रह्म वेद सः ब्रह्मैव भवति इत्युच्यते। आदौ यस्य ज्ञानमुच्यते तत् परमत्वेन विशेषितं। यः परमं ब्रह्म वेद, न केवलं ब्रह्म किन्तु परमं ब्रह्म यः वेद सः केवलं ब्रह्म भवति। ज्ञानं परमब्रह्मणः, भवनं ब्रह्मण एव, केवलं ब्रह्मणः न तु परमब्रह्मणः। यः परमं ब्रह्म वेद सः परमं ब्रह्म भवति इति नोक्तं। तस्मात् परं ब्रह्म यः जानाति सः स्वयमपि ब्रह्म भवति, पूर्णो भवति इत्यर्थः। ब्रह्मवेद ब्रह्मैव भवति। अपि च अत्र पुरा उक्तानि सर्वाण्यपि अत्रापि अन्वयितुं शक्यन्ते। बृहज्जातिजीवकमलासनशब्दराशिषु इति ब्रह्मशब्दस्य जीवपरत्वं, तथा अन्योप्यर्थः भवति। भूप्राप्तौ इति धातुर्वर्तते। यद्यपि वैयाकरणानां रीत्या अयम् आत्मने भाषः भवते इति वक्तव्यं, भवति इति न भवति, परन्तु चन्द्रादयस्तु मन्यन्ते सर्वस्मादुभयं मतमिति। प्राचीनव्याकरणे आत्मने भाष परस्मै भाष व्यवस्था नासीत्, सर्वेषामपि धातूनाम् उभयपदित्वम् आसीत्। तस्मात् भूप्राप्तौ इति धातोः भवति इत्यस्य प्राप्नोति इत्यर्थः। यः ब्रह्मवेद सः ब्रह्मैव भवति, प्राप्नोति इत्यर्थः। एतादृशप्रयोगः अन्यत्रापि दृश्यते। तं यथा यथा उपासते तदेव भवति इत्यन्या श्रुतिः। तं यथा यथा उपासते, येन येन प्रकारेण उपासते तं तं प्रकारं भवति, प्राप्नोति इत्यर्थः। तत्र सर्वेषाम् अभिमतोऽयमर्थः, भवति इत्यस्य प्राप्नोति इत्यर्थः। भवति इति तद्भावं गच्छति, नैव तत् प्राप्नोति इत्यर्थः। सर्वेषाम् अभिमतोऽयमर्थः। तत्र तस्यां श्रुतौ यथा उपासते तदेव भवति, तथा भवति इत्यर्थः। यथा उपासते तथा भवति, तद्भावं प्राप्नोति इत्यर्थः। तत्र प्राप्नोति इत्यर्थे भूधातुः प्रयुक्तः सर्वेषां सम्मतः। तद्वत् अत्रापि भूधातुः भूसत्तायाम् इत्येतस्मात् धातोः नेदं रूपं, किन्तु भूप्राप्तौ इत्यस्मात् धातोः रूपं। तस्मात् ब्रह्म यो वेद सः ब्रह्म भवति, प्राप्नोति इत्यर्थः। एवमप्यर्थः स्यात्। अथवा ब्रह्म एव भवति, जीव एव भवति, न तु परमात्मभावं प्राप्नोति इत्यर्थः स्यात्। तत्र अत्र काचन वाचोयुक्तिः मध्वाचार्यैः तत्त्वनिर्णये प्रदर्शिता। ब्रह्मवेद ब्रह्मैव भवति इत्युक्ते यः ब्रह्म जानाति सोऽपि ब्रह्म भवति इत्यर्थः। सत्यम्, अङ्गीक्रियते। यः ब्रह्म जानाति सोऽपि ब्रह्म भवति। एतावता यत् ब्रह्म सः व्यजानात् तदेव ब्रह्म स भवति इति कथं ज्ञायते? यद् ब्रह्म सः व्यजानात् तदेव ब्रह्म भवति इति केन उच्यते? तेन ब्रह्म ज्ञातम्, अनेनापि येन ब्रह्म ज्ञातं तेनापि ब्रह्मणा भूतम्। अयमपि एको ब्रह्म, तदपि एकं ब्रह्म।
परन्तु तदेव ब्रह्म सत्यं तदेव ब्रह्म अयमासीत् इति कथं ज्ञायते तत्र दृष्टान्तः उच्यते मध्वाचार्यैः सम्पूज्य ब्राह्मणं भक्त्या शूद्रोऽपि ब्राह्मणो भवेत् इति पुराणेषु पठ्यते ब्राह्मण आराधनेन शूद्रस्यापि ब्राह्मण्यं भवति इति यः ब्राह्मणम् आराधयति किं स शूद्रः स एव ब्राह्मणो भवति न हि स एव ब्राह्मणो भवति किन्तु सोऽपि ब्राह्मणो भवति तद्वत् यः पूर्णं ब्रह्म जानाति सोऽपि पूर्णो ब्रह्म भवति तस्यापि पूर्णत्वं यथासम्भवं भवति इत्येतावदेव अर्थः तत्र ऐक्यं न प्रतिपाद्यते अथवा एव शब्दः एवौपम्ये अवधारणे एव शब्दः अवधारणे यथा वर्तते तथा उपमार्थे च वर्तते यः ब्रह्म जानाति सोऽपि ब्रह्म इव भवति एव शब्दः उपमानार्थश्चेत् तादृशः प्रयोगः वेदेषु दृश्यते वा दृश्यते वैष्णवं वामनमानवेत स्पर्धमानो विष्णुरेव भूत्वेमान् लोकान् अभिजयति विष्णुरे यः वैष्णवं यागं करोति तत्र तेन यागेन विष्णुरेव भूत्वेमान् लोकान् जयति इति श्रूयते न हि ब्राह्मणवाक्यमिदं कुत्र इति ज्ञातव्यं वेदब्राह्मणभागेषु पठ्यते विष्णुरेव भूत्वा इमान् लोकान् जयति इति यः यागं करोति वैष्णवं यागं करोति सः विष्णुरेव भूत्वा इमान् लोकान् न केनापि वेदान्तिना यागकरणेन विष्णुभवनं प्रतिपाद्यते विष्णुस्वरूपप्राप्तिः प्रतिपाद्यते तेन तत्र सर्वैरपि वेदान्तिभिः एवमुच्यते यः वैष्णवं यागं करोति सोऽपि विष्णुरिव सर्वसमर्थो भूत्वा लोकान् जयति इति विष्णुरेव भूत्वा इत्यत्र विष्णुरिव भूत्वा इति सर्वैरपि अर्थः क्रियते तस्मात् इवार्थः एव शब्दः एवं वैदिकनिघण्टुरपि पठति किं पठति इव वद्वा एवमेव इति इव वत् वा एवम् एव एते पञ्चशब्दाः सादृश्यार्थाः इति वैदिकनिघण्टौ पठ्यते तस्मात् एव शब्दस्य सादृश्यार्थत्वं वैदिकनिघण्टौ दृष्टं वेदे प्रयोगश्च दृष्टः अत्रापि सः अर्थः क्रियतां ब्रह्मवेदयः सः ब्रह्म इव भवति तस्मात् ब्रह्मत्वं नाम ब्रह्मितत्वं पूर्णत्वम् इत्यर्थे सर्वत्रापि यत्र यत्र अभेदव्यपदेशः दृश्यते तत्र सर्वत्रापि पूर्णत्वपरिवसानेन अर्थः सङ्गच्छते न क्वापि अभेदः प्रतिपाद्यते बुद्धिसारूप्यम् एकस्थानस्थितिः एवम् अभिव्यक्तिस्थानं बुद्धिसारूप्यं स्थानसारूप्यं पूर्णत्वञ्च एतान् अर्थान् विवक्षित्वा सर्वाणि अभेदवाक्यानि सङ्गमयितुं शक्यन्ते न क्वापि अभेदः प्रतिपाद्यते इत्यलं विस्तरेण